सर्वेभ्यः नमस्कारः। अष्टाध्यायी पारायणाभ्यासः इति वर्गं प्रति सर्वेभ्यः स्वागतम्। मङ्गलश्लोकैः कक्ष्यायाः प्रारम्भं कुर्मः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। आदौ अद्य पुरातनपाठस्य पुनरावृत्तिं कुर्मः। Let us practice the previous previous lesson. Those who would like to chant, kindly raise your hand. आदौ ये पूर्वयोः कक्षयोः नोक्तवन्तः ते एव हस्तम् उन्नयन्तु. Those have not chanted in the previous two classes, kindly raise your hand. Sonia Bhagini. नमस्कारः। नमस्कारः। तृतीयाध्याये प्रथमः पादः प्रत्ययः परश्च आद्युदात्तश्च अनुद्दतौ सुपितौ गुप्तिच्कित्भ्यः सन् मान् बधदांशान्भ्यो दीर्घश्चाभ्यासस्य धातुः कर्मणः समानकर्तृकादिच्छायां वा सुप आत्मनः क्यच काम्यच्च उपमानादाचारे कर्तुः क्यं सलोपश्च हृषादिभ्यो भुव्यद्वेर्लोपश्च हलः लोहितादिग्धाभ्यः कष्टाय क्रमणे कर्मणो रोमन्थतपोभ्यां वर्तिच्चरोः बाष्पोष्माभ्याम् उद्वमने शब्दवैरकलहाभ्यः करणे सुखादिभ्यः कर्तृवेदानायां नमो वरिवश्चित्रन्नः क्यच्छ पुच्छभाण्डचीवराङ्निञ् मुन्दमिश्रग्लक्ष्णलवनव्रतवस्त्रहलकलकृततूस्तेभ्यो निच धातोरेकाचोहालदे धन्यवादः। धन्यवादः। अनुराधा भगिनी 20 seconds from 22. नमस्कारः। 20 सेकेंड धातोरेकाचोहलादे. Yes. 20 सेकेंड धातोरेकाचोहलादे क्रिया समविहारे यं नित्यं कौटिल्ये गतौ लुप सदचर जप जभ दह दश ग्रूभ्यो भाव गर्हायां सत्यापपाश रूप वीणा तूल श्लोक सेना लोम त्वच वर्म वर्ण चूर्ण चुरादिभ्यो णिच हेतुमती च कण्डवादिभ्यो यक गुपू धूप विचि पणिभ्य आयः रुतेरियंग कमेर्निंग आयादय आर्धधातुके वा सनाद्यन्ता धातवः स्यतासि लुटोः सिब्बहुलं लेटि कास्य प्रत्ययः दाम मंत्रे लिटि इजादेश्च गुरुमतोर्नृच्छ दयायासश्च उषविद जागृभ्योऽन्यतरस्यां भीरी भ्रूहुवां श्लुवच्च
क्रियाचानुप्रयुज्यते लिटि विदाङ्कुर्वन् त्वित्यस्यन्यतरस्याम् विदाङ्कुर्वन् अभ्युत्सादया त्वित्यन्यतरस्याम् विदाङ्कुर्वन् त्वित्यन्यतरस्याम् अभ्युत्सादयां प्रजनयां चिकयां रमयामकः पावयां क्रियात् विदाम क्रन्निच्छति छन्दसि च्लीलुङ्गी च्ले सिच् शल इगुपथात् निटः स श्लिष् आलिङ्गने न दृशः श्लेष आलिङ्गने श्लिष आलिङ्गने न अस्तु दृशः धन्यवादः धन्यवादः नेक्स्ट लंका सूर्या भगिनी नमस्ते महोदय। नमस्कारः 42 ನಲ್ಲಿ 42 ಶ್ರೀಲುಂಗಿ ಶ್ಲೇ ಶಿಚು ಶರ ಯುಗಪದ your voice is very feeble ಶ್ರೀಲುಂಗಿ ಶ್ಲೇ ಶಿಚು ಶರ ಯುಗಪದ ನಿಟಃ ಸಹ ಲಿಖ ಆಲಿಂಗನೆ ನ ದೃಶಃ निसृदृसृभ्यः कर्तरि छङ्ग विभाषाधेट्स्योः गुपेश्छन्दसि नेनयति ध्वन नो नयत्वनयत् नो नयति ध्वन नो नयति ध्वनयत्येलयत् नो नयति ध्वनयत्येलयत् यतिभ्यः अस्यति वक्तिक्ष्या अस्यति वक्तिक्ष्यातिभ्यो इति सिचित् वर्ष आत्मने पदेष्वन्यतरस्याम् उषादिद्युतादिद्युताद्रुदित परस्मैपदेषु सत्तिभ्यश्च इरितो वा जृस्तम्भुमृक्षु जृस्तम्भुमृचु मृचु गृचु गृचु ग्लुचु ग्लुचु ग्लुश्चु ग्लुश्चु स्विभ्यः च रुमृद्रुरुभ्यश्छन्दसि छिन्ते पदः दीपजनबुध पूरितायिभ्यो अन्यतरस्याम् अच कर्मकर्तरि दुहश्च धन्यवादः धन्यवादः anyone else who would like to chant kindly raise your hand महोदय अष्टमन्येतिम् अत्र सिम्बल् न दृश्यते परन्तु अहम् अष्टमन्येतिम् अत्र सिम्बल् न दृश्यते परन्तु अहं अस्तु तत्रैव रैट् हैण्ड् मध्ये रियाक्ट् इति अस्ति वा दृश्यते अत्र हार्ट् सिम्बल् मध्ये रियाक्ट् शेर् रियाक्ट् मध्ये रैस् मै हैण्ड् इति आप्शन् भवति इदानीम् अनुमति अस्ति वा तद् वदन्तु अनुमतिः अस्ति परं तद् कुत्र अस्ति इति उक्तः चेत् यदा भवान् नैव वदतु चिन्ता नास्ति वदतु इदानीमेव वदतु 64 65 नरुदः 62 तः वदतु अचः कर्मकर्तरि दुहच्च नरुदः तपोनुतापे च चिन्भावकर्मणोः सार्वधातुके एक कर्तरि शप् दिवादिभ्यस्य न वाभ्रा
वाभ्रासभ्रासभ्रमुक्रमुक्लमुत्रिसि त्रसित्रुटिलशः यशोऽनुपसर्गात् सम्यसच्च स्वादिभ्यः स्नुः श्लुभः श्रुच अक्षोऽन्यतरस्याम् तनूकरणे तथ्यः युधादिभ्यः स्यः युधादिभ्यः स्न्यम् तनादिकृभ्यः धिन्वकृण्योच्च धिन्वि कृण्व्योरच धिन्विकृण्व्योरच क्रियादिभ्यस्न्या अनम् नमनम् धन्यवादाः सम्यक् उक्तं वेल् रिसैटेड् धन्यवादाः नेक्स्ट् हेमावती भगिनी हेमावती शङ्कर From which Mahodaya? 82 82. अस्तु एकनिमिषम्. स्तन्भुस् तुन्भुस् कन्भुस् कुन्भुस् कुञ्भ्यः श्नुश्च हलश्नः शानझौ छन्दसि शायजपि व्यत्ययो बहुलं लिङ्ग्याशिष्यं कर्मवत् कर्मणा तुल्यक्रियः तपस्तपः कर्म कस्यैव न दुहस्नुनन मां यक्षिणौ कुशिरजोः प्राचा क्षम्यताम् एतत् न पाठितुं शक्यते न महोदय क्षम्यताम् न पाठितं एकमशीतितमपर्यन्तमेव तदेव तत्र न पाठितं कथं वदति इति चिन्तितवान् अस्तु प्रत्ययः तः वदतु प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ सुप्पितौ कुप्तिकिद्भ्यः सन् मान् भदान् शान्भ्यो दीर्घश्चाभ्यासस्य मान् बधधान् शान्भ्यो मान् बधदान् दान् इत्यत्र महाप्राणः नास्ति मान् बधदान् अस्तु मान् बधदान् शान्भ्यो दीर्घश्चाभ्यासस्य धातोः कर्मणः समानकर्तृकादिच्छायां वा सुप आत्मनः क्यच काम्यच्च उपमानादाचारे कर्तृक्यंसलोपश्च वृषादिभ्यो भुव्यच्वेर्लोपश्च हलः लोहितादिडाज्भ्यः क्यश कष्टाय क्रमणे कर्मणो रोमान्ततपोभ्यां वर्त्रि चरोः बाष्पोष्मभ्यामुद्वमने शब्दवैरकलहाभ्रकण्वमेघेभ्यः करणे सुखादिभ्यः कर्तृवेदनायां नमो वरिवश्चित्रडः क्यच पुच्छभाण्ड चीवराण्यङ् मुण्डमिश्र लवण व्रत वस्त्र हल कल कृत तूस्तेभ्यो णिच. उत्तमम् धन्यवादः नागश्री तस्मादारभ्य नागश्री आदौ श्रूयते वा? मया करणीयं वा बालकृष्ण? एकं क्षणं श्रूयते वा? नागश्री भगिनी यस् नागश्री भगिनी यू कैन स्टार्ट उत्तरतः 22 धातोरेकाचलो हलादेः क्रियासमभिहारे नित्यं
नित्यं कौटिल्ये गतौ लुपसदचरजपजभदः शग्रिभ्यो भावगाह्यायां सत्यापपाशरूपवीणातूलश्लोकसेनालोम त्वचवर्मवर्णचूर्ण चूरादिभ्यो णिच हेतुमति च गङ्गवादिभ्यो यक गुपूधुविक्षिपणिपनिभ्यः आयः पुनः ऋतेयण कर्मेण्यण आयदाय आर्धधातुके वा सनाद्यन्ताधातुके वा सादिन्त धातवः सनाद्यन्ताधातवः अस्तु धन्यवादाः सम्यक् उक्तम् इतोपि अभ्यासः करणीयः वाट् इस् युर् नेम् नागश्री अहं शार्वरी अस्मि एतत् मम माता शार्वरी ध्वनिः न ज्ञातः अस्तु अस्तु मातुः एतद् मध्ये आगतवती वा अस्तु अस्तु आं सम्यक् उक्तं शार्वरी धन्यवादः एतत् माता ज्ञातवान् अस्तु धन्यवादाः सम्यक् उक्तं नेक्स्ट् श्रीरञ्जनी मोहन रामन् नमस्कारः नमस्कारः 32 आयादय आर्धधातुके वा धनाद्यन्तादातवः स्यातासि लुठोः स्यतासीर्लुटोः स्यतासि लुटोः बहुलं लोटि लेटि बहुलं लेटि कास्प्रत्ययात् आमन्त्रिते लिटि इजादेश्च गुरुमतो नृच्छ दयायासश्च उषविद just a minute. उषविदजागृभ्योऽन्यतरस्याम् Did something is obstructing. उषविदाजागृभ्यो न्यतरस्यां बीक्री बृह्वां श्लुवच्छ कृञ्चानुप्रयुज्यते लिटि विदां कुर्वन्त्वित्यन्यतरस्याम् धन्यवादः बालकृष्णन् महोदय कस्मात् आरभ्य 42 द्विचत्वारिंशत् अस्तु जानामि नमस्ते अभ्युत्सादयामि
प्रजनयांसि प्रजनयांसि कयां समाय किञ्चित् दोषः अस्ति अभ्युत् सावयान् प्रजनयांस चिकैह्यामयामः सावयां क्रियाद् विधामत् सन्निधि छन्दसि श्री लुङ् शिलेः सिच् शल सल यिघुब धानिजः ह्यसः अग्रे अग्रे महोदय दोषः अस्ति अस्तु स्ले लुङे स्लेः सिच् शल शल युगवधा गनिरः कृशः श्लिश आलिङ्गने नादृशः निश्चित् चलति अतः किञ्चित् पठने श्रमः अस्ति श्लेष आलिङ्गने नादृशः निश्चित् दृश्यभ्यः कर्तरि च विभाषा द्वयोः भुवेत् छन्दसीस् नो नयति ध्वन नो नयति ध्वनयत्येलयत्यद्दयतिभ्यः नो यः अस्य हि पत्तिक्यधिभ्यो अङ् लिबि सिचिङ्कच्छ आत्मनेपदेषु अन्यदरस्यां च आत्मनेपदे अन्यदरस्याम् अग्रे अग्रे आत्मे अस्तु अस्तु उषादिभ्यः परस्मैपदेषु सत्ति सत्यतिभ्यश्च हरितो वास जरुस्थ दृश्य बुद्धश्च शंप्लुच्च चंबुच्च ग्रच्छुग लुच्छुक लुंजुच्च चित्तभ्य कृ मृधुर रुहिभ्य छन्दसि चिन्ते पदः धन्यवादाः धन्यवादाः सम्यक् उक्तं चिन्ते पदः धन्यवादाः पदः धन्यवादाः अस्तु नेक्स्ट उमा चेतन भगिनी दीपजन बुध पूरिधा उमा चेतन महोदय उमा चेतन महोदय from which one 61 दीपजन बुध पूरितायिभ्योऽन्यतरस्याम् अच कर्म कर्तरी दुहश्च न रुधः तपोनुतापे च चिन्भावकर्मणोः सार्वधातुके यक कर्तरी शप दिवादिभ्यः श्यन् वा भ्राश्भ्राशभ्रमुक्रमुक्लमुत्रसित्रुटिलशः यशोनुपसर्गात् संयसश्च स्वादिभ्यः श्नुः श्नुवः श्रुच अक्षोऽन्यतरस्यां तनूकरणे तक्षः तुदादिभ्यः शः रुदादिभ्यः श्नं तनादिकृभ्य उहु धिन्विकृण्योरच क्रियादिभ्यः श्ना स्तन्भुस्तुन्भुस्कुन्भुस्कुन्भ्य श्नुश्च
हलहश्नः शानञ्जौ अहं न दृश्यते अलम् अलम् भगिनि ओके धन्यवादाः नेक्स्ट् ज्योत्स्ना भगिनि ज्योत्स्ना ज्योत्स्ना भगिनि आं श्रूयते वा आं श्रूयते 81 onwards 81 पर्यन्तमेव कृतं खलु क्षम्यतां पुनः पुनः तद्विस्मर्यते पुनः प्रत्ययः प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ सुप्पितौ गुप्तिच्किद्भ्यः सन् मान् बधदांशान्भ्यो दीर्घश्चाभ्यासः नो मान् बधदांशान्भ्यो दीर्घश्चाभ्यासस्य धातोः कर्मणः समानकर्तृकादिच्छायां वा सुप आत्मनः क्यच काम्यच्च उपमानादाचारे कर्तुः क्यंसलोपश्च भृशादिभ्यो भुव्यच्वेर्लोपश्च हलः स्क्रोल् कर्तुं शक्नोति वा महोदय कृपया लोहितादिडाज्भ्यः क्यश कष्टाय क्रमणे कर्मणो रोमन्थतपोभ्यां वर्तिचरोः बाष्पोष्मभ्यामुद्वमने शब्दवैरकलहाभ्रकण्वमेघेभ्यः करणे सुखादिभ्यः कर्तृवेदनायां नमो वरिवश्चित्रङः क्यच पृच्छभाण्डचीवराण्णिङ् किञ्चित् स्क्रोल् करोतु धन्यवादाः मुण्डमिश्रश्लक्ष्णलवणव्रतवस्त्रहलकलकृततूस्तेभ्यो णिच धातोरेकाचो हलादेः क्रियास् धातोरेकाचो हलादेः अलम् अलम् भगिनि क्रियासमभिहारे यङ् अस्तु एकवारं धन्यवादाः पञ्च 55th सूत्रं मया किञ्चित् वादयतु सम्यक् 55 वदामि वा न वा एकः क्लेशः अस्ति वदतु पुषादिद्युताद्लिदित कीदृशं वदनीयम् सम्यक् उक्तं पुषादिद्युतादिल्यदितः दिलिदितः पुषादिद्युदाद्लिदितः परस्मैपदेषु पुषादिद्युदाद्लिदित सम्यक् वा सम्यक् वा दिलिदितः सम्यक् दिलिदित अस्तु धन्यवादाः धन्यवादाः नेक्स्ट् कम् बेक् अपराजिता 22 महोदय वेङ्कटसुब्रह्मण्यं महोदय चत्वारिंशत् सूत्रपर्यन्तं मया उक्तमासीत् ततः वक्तव्यमिति अस्तु तर्हि प्रतीक्षतां भाग्यलक्ष्मी भगिनी महोदय नमस्ते महोदय नमस्कारः श्रूयते आं श्रूयते सम्यक् श्रूयते धातोरेकाचो हलादे क्रिया समभिहारे यं नित्यं कौटिल्ये गतौ लुपसदचर जप जभ दह दश गृभ्यो भावगर्भायां
सत्यापपाशरूपवीणातूलश्लोकसेनालोमत्वच चूरादिभ्यो णिच हेतुमति च कण्ड्वादिभ्यो यक गुपूधूप विच्चिपणिपनिभ्य आयः कृतेरियं कमेर्निं आयादय आर्धधातुके वा सनाद्यन्ता धातवः स्यत्तासि लृलुटोः सिब्बहुलं लेटि कास् प्रत्ययादाममन्त्रे लिटि इजादेश्च गुरुमतो नृत्यः दयायासश्च उषविदजागृभ्योऽन्यतरस्यां भीक्रीबृहुवांश्लुवच्च कृञ्चानुप्रयुज्यते लिटि विदाङ्कुर्वन्त्वित्यन्यतरस्यां सम्यक् अलं धन्यवादाः। इदानीम् अपराजिता वदतु। विदाङ्कुर्वन्त्वित्यन्यतरस्याम् अभ्युत्सादयां प्रचनयाञ्चिकयां रमयामकः पावयां क्रियाद्विदामक्रन्निति छन्दसि श्लिलुहि श्लेषि च शल इगुपधादनिटः क्षः श्लिष आलिङ्गने न तत्र दृशः शलैगुपधादनिटः क्षः शल इगुपधादनिटः क्षः श्लिष आलिङ्गने न दृशः निःश्रिदृसृभ्यः कर्तरि चङ् विभाषाधेक्ष्व्योः गुपेश्छन्दसि नो नयति ध्वनयत्येलयत्यर्दयतिभ्यः अस्यति वक्तिख्यातिभ्यों लिपिसि जिह्वश्च आत्मनेपदेष्वन्यतरस्यां पुषादित्युदाद्दिरदितः परस्मैपदेषु सर्तिशास्त्यर्थिभ्यश्च ईरितो वा जृस्तम्भुं ऋचुं लुचुग्लुचुग्लुचुग्लुञ्चुष्विभ्यश्च कृमृद्रुहिभ्यश्छन्दसि चिन्ते पदः दीपजनबुधपूरितायिप्यायिभ्योऽन्यतरस्याम् अचः कर्मकर्तरि दुहश्च न रुधः तपोनुतापे च चिन्भावकर्मणोः सार्वधातुके यक् कर्तरि शप् दिवादिभ्यश्यन् वा भ्राशभ्लाशभ्रमुक्लमुत् वा भ्राशभ्राशभ्रमुक्लमुक्रमुत्रसि त्रुटिलशः यशोनुपसर्गात् संयसश्च स्वादिभ्यश्नुः श्रुवश्रुच अक्षोण्यतरस्यां तनूकरणे तक्षः तुदादिभ्यशः रुदादिभ्यश्नं तनादिकृन्भ्य उः धिन्विकृन्योरच क्रियादिभ्यश्न अस्तु अलमलमलं धन्यवादः महोदय। धन्यवादाः। देवव्रत राम राम महोदय। हम्म, कण्ठस्थीकृतं महोदय। कति? शतं महोदय। अस्तु प्रारम्भतः वदतु। अस्तु मध्ये महोदय। मध्ये न पृच्छामि, साक्षात् वदतु। यदा पूर्णपादस्य कण्ठस्थीकरणं जायते तदा मध्ये मध्ये पृच्छामि। अस्तु महोदय। अथ पाणिनीयसूत्रपाठे तृतीयाध्याये प्रथमः पादः। प्रत्ययः परश्च आद्युदातश्च अनुदातौ सुप्तितो गुप्तिच् किद्भ्यः मन्वदधांशान्भ्यो दीर्घश्चाभ्यासस्य धातोः कर्मणः समानकर्तृकादिच्छायां वा सोप आत्मनः क्यश काम्यच्च सुप उपमानादाचार्य आत्मनः पुनः सुप आत्मनः सुप आत्मनः क्यच हम्म,
काम्यच्च उपमानादाचारे कर्तुः किंसलोपश्च पृषादिभ्यो भुव्यच्वेर्लोपश्च हलः लोहितादिदाढ्भ्यः कष्टाय क्रमणे कर्मणो रोमन्ततपोभ्यां वत्तिचरोः बाष्मोष्मभ्यामुद्वमने शब्दवैरकलहाभ्यः कण्वमेघेभ्यः करणे सुखादिभ्यः कर्तृवेदनाय नमो वरिवश्चित्रङः क्यश पुच्छभाण्डजीवराण्णिङ् मुण्डमिश्रश्लक्ष्णलवणव्रतवस्त्रहलकलकृततोस्तेभ्यो णिच धातोरेकाचो हलादेः क्रियासमभिहारेयङ् नित्यं कौटिल्ये गतो अस्तु अलम् अलम् लुपसदचरजपदाध अधुना अलम् धन्यवादाः धन्यवादः महोदय नेक्स्ट् श्रीविद्या श्रीविद्या Can I start from 41? then wait अखिला शेषाद्रि भगिनी नमस्ते महोदय नमस्कारः कण्ठस्थी कृतवती महोदय कति सम्पूर्णपदं जानामि गतचक्रे एव सम्यक् सम्यक् मध्ये मध्ये अधुना न पृच्छामि भवती साक्षात् वदतु अनन्तरं पृच्छामि इदानीं कुतः आरम्भं करोमि धातोरेकाचो हलादेः क्रियासमुपहारेय धातोरेकाचो हलादेः क्रियासमभिहारेयं नित्यं कौटिल्ये गतौ रूपसदचर जप जभदह दशग्रभ्यो भावगर्भायां सत्यापपाशरूपवीणा श्लोकसेनालोमत्वच वर्मवर्णचूर्णचुरादिभ्यो निच हेतुमति च कण्ड्वादिभ्यो यत् गुपूधूपविच्छिपणिपनिभ्य आयः ऋतेरेयं कमेर्णिं आयादय आर्धधातुके वा सनाद्यन्ता धातवः सितासील्लुटोः सिब्बहुलल्लेति कास्प्रत्ययादाममन्त्रे लिटि विजादेश्च गुरुमतो नृद्धः दयायासश्च उषविदजागृभ्योऽन्यतरस्यां धीः ह्रीभृभुवां श्लुवच्च पिञ्चानुप्रयुज्यते लिटि विदां कुर्वन्त्वित्यन्यतरस्यां धन्यवादाः सम्यक् उक्तम् धन्यवादः इदानीं श्रीविद्या वदतु अभ्युत्सादयां प्रजनयां चिकयां रमयामकः पावयां क्रियाद्विदामक्षन्निच्छन्दसि श्लिनुनि श्लेस्सिच शलैकुपधातन्निटहप्सः श्लिशालिङ्गने न दृशः निःसृद्रुभ्यः कर्तरि च विभाषाधेक्ष्योः कुपेश्छन्दसि नो नयति ध्वनयत्येलयत्यर्दयतिभ्यः अस्य विभक्तिख्यातिभ्यों लिपिसि चिह्वश्च आत्मनेपदेष्वन्यतरस्याम् उषादिद्युताद्यलिदितः परस्मैपदेषु सत्तिशास्त्यर्तिभ्यश्च इदितो वा स्तम्भुं ग्लुचुग्लुचुग्लुचुग्लुञ्चुष्विभ्यश्च कृमृदृरुहिभ्यश्छन्दसि चिन्ते पदः दीपजनबुधपूरितायिप्यायिभ्योऽन्यतरस्याम् अचः कर्मकर्तरि दुहश्च न रुधः तपोनुतापे च चिन्भावकर्मणोः सार्वधातुके यक् कर्तरिषपु दिवादिभ्यश्यन् वाभ्राशभ्राशभ्रमुक्रमुत्रमुत्रचित्कृटिलशः पुनः वाभ्राश वाभ्राशभ्राशभ्रमुक्रमुत्रमुत्र
रसित्रुटिलशः यशोनुपसर्गात् संयसश्च स्वादिभ्यश्नुः श्रुवश्रु च अक्षोण्यतरस्यां तनूकरणे दक्षः कृदादिभ्यश्नं तनादिकृभ्य धिन्विकृण्यो रच क्रियादिभ्यश्ना नास्ति। धन्यवादाः, सम्यक् उक्तम्। धन्यवादाः। इदानीं नूतनपाठम् आरम्भं कुर्मः। विहान् अस्ति वा? विहान् अंशरश्मि शेर् स्क्रीन् दृश्यते वा? अंशर दृश्यते। क्रियादिभ्यश्ना तन्भु स्तुन्भु स्तन्भु स्कन्भु स्कुन्भु स्क्विभ्यः श्नुश्च हलश्नश्चानद्धौ छन्दसि शायजपि व्यत्ययो बहुलम् लिङ्याशिष्यं कर्मवत् कर्मणा तुल्यक्रियः तपस्तपः कर्मकस्यैव न दुह स्नुनमां यच्चिणौ कुशिरजोः There are two pathas here, Kushiranjoho, Kushirajoho. Both are there. We will, what does the audio say? We have to look at it and then we will take 1 minute. Kushirajoh prajamshyan parasmai. So audio is saying Kushirajoho. Okay. So we will go with Kushirajoho. Kushirajoho. Prachamshyan Parasmai padancha Dhatoho Tatropapadam saptamistham Kridating Vasarupostriyam Krityaha Tavyani yaraha Achoyat Poradupadhat Shakisahoscha Gadamadacharayama
गदमदचर गदमदचर यमश्चानुपसर्गे यमश्चानुपसर्गे अवद्यपण्यवर्या अवद्यपण्यवर्या गर्ह्य गर्ह्य पणितव्यानिरोधेषु पणितव्यानिरोधेषु वह्यङ्करणम् वह्यङ्करणम् अर्यस्वामि वैश्ययोः अर्यस्वामि वैश्ययोः उपसर्या काल्या प्रजने उपसर्याकाल्या प्रजने अजर्यं संगतम् अजर्यं संगतम् वदस्सुपि क्यप्च वदस्सुपि क्यप्च भुवो भावे भुवो भावे हनस्तच हनस्तच येतिस्तु एतिस्तु शास्वृदृ शास्वृदृ जुषः क्यप् जुषः क्यप् ऋदुपधात् ऋदुपधात् चाक्लुपि चाक्लृपि श्रुतेः ईचखनः ईचखनः भ्रियासंज्ञायाम् मृजेर्विभाषा राजसूयसूर्यमृषोद्य रुच्यकुप्य कृष्टपच्याव्यथ्याः पृष्ठपच्याव्यथ्याः भिद्यौध्यौ नदे विद्योध्यौ नदे पुष्यसिद्धौ नक्षत्रे पुष्यसिद्ध्यौ नक्षत्रे विपूय विनीय जित्याः मुञ्जकल्कहलिषु प्रत्यपिभ्याम् ग्रहेश्छन्दसि पदास्वैरि बाह्यापक्ष्येषु च विभाषाकृवृषोः युग्यञ्च पत्रे अमावास्यदन्यतरस्याम् छन्दसि निष्टर्क्य देवहूय प्रणीयोन्नीयोच्छिष्य मर्यस्तर्याध्वर्य खन्यखान्यदेवयज्ञा खन्यखान्यदेवयज्ञा
खन्यखान्यदेवयज्ञा आपृच्छ्य प्रतिशीव्य आपृच्छ्य प्रतिशीव्य ब्रह्मवाद्य भाव्यस्ताव्य ब्रह्मवाद्यभाव्यस्ताव्य उपचाय्य प्रीडानि उपचाय्य प्रीडानि. This is the biggest sutra in this pada. Rihalornyat ऋहलोऽन्यत् ओरावश्यके ओरावश्यके आसुयुवपिरपि आसूयुवपिरपि लपित्रपि चमश्च लपित्रपि चमश्च आनाय्यो नित्ये आनाय्यो नित्ये प्रणाय्यो सम्मतौ प्रणयो सम्मतौ पाय्यसान्नाय्य निकाय्य पाय्यसान्नाय्य धाय्याः धाय्याः मानहविर्निवास मानहविर्निवास सामिधेनीषु सामिधेनीषु क्रतौ कुण्डपाय्य क्रतौ कुण्डपाय्य सञ्चाय्यौ अग्नौ परिचाय्योपचाय्य समूह्याः अग्नौ परिचाय्योपचाय्य समूह्याः चित्याग्निचित्ये च चित्याग्निचित्ये च नुल्तृचौ ण्वुल्तृचौ नन्दिग्रहिपचादिभ्यो नन्दिग्रहिपचादिभ्यो ल्युणिन्यचः ल्युणिन्यचः इगुपधज्ञा इगुपधज्ञा ईकिरः कः प्रीकिरः कः आतश्चोपसर्गे आतश्चोपसर्गे पाघ्राध्माधेट् पाघ्राध्माधेट् दृशशः अनुपसर्गाल्लिम्पविन्द अनुपसर्गाल्लिम्पविन्द हारिपारिवेदि उदेजि धारिपारिवेत्युदेजि तेति साति साहिभ्यश्च चेति सातिसाहिभ्यश्च ददाति दधात्योः ददात्योः विभाषा ज्वलिति कसन्तेभ्यो नः ज्वलिति कसन्तेभ्यो नः स्याद्व्यधास्रु संस्रवतीर्णवसा वहृलिह श्लिष
वह्रलिह श्लिष वह्रलिह श्लिष स्वशश्च श्वसश्च श्वसश्च पुनः वदामि स्याद्व्यधास्रु श्याद्व्यधास्रु श्याद्व्यधास्रु संस्रवतीनवसा संस्रवतीर्णवसा संस्रवतीर्णवसा अवहृलिह श्लिशस्वशश्च वह्रलिह श्लिष श्वसश्च पदच्छेदसमये अवहृ इति वदतु परन्तु यदा अमोघा तत् भवतां पुस्तके अवहृ इति अस्ति वा वहृ इति अस्ति वा? अवहृ इत्येव अस्ति। अवहृलिह श्लिशस्वशश्च श्लिषश्वसश्च अवहृलिह श्लिषश्वसश्च दुन्योरनुपसर्गे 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 विभाषाग्रहः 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 गेहे कः गेहे कः गेहे कः शिल्पिनिष्वन् शिल्पिनिष्वुन् शिल्पिनिष्वुन् गस्थखन् गस्थकन् गस्थकन् नुट् च ञुच्च ञुच्च हश्च व्रीहिकालयोः हश्च व्रीहिकालयोः हश्च व्रीहिकालयोः पृसृल्वः समभिहारे उन् पृसृल्वः समभिहारे वुन् पृसृल्वः समभिहारे वुन् आशिषि च आशिषि च आशिषि च प्रत्ययो मुण्डविदान्दीपजनक्रियादिभ्यः प्रत्ययो मुण्डविदान्दीपजनक्रियादिभ्यः प्रत्ययो मुण्डविदान्दीपजनक्रियादिभ्यः अवद्ययुग्यं च स्याद्व्यधादश अवद्ययुग्यं च स्याद्व्यधादश अवद्ययुग्यं च स्याद्व्यधादश Total there are 150 sutras, 10 sutras out of the 20 sets, 20 into 7, 140 plus 10, 150 sutras in this Prathama Pada. So, iti Paniniya Sutra Pathe Tritiyadhyaye इति पाणिनीयसूत्रपाठे तृतीयाध्याये इति पाणिनीयसूत्रपाठे तृतीयाध्याये प्रथमः पादः प्रथमः पादः प्रथमः पादः Dhanyavadaha. We will end the class today. We have finished. Some practice was done yesterday. Today some practice was done. We will do the teaching of this second half for another 2 classes. And then we will go for the, meanwhile practice will happen. As and when students are supposed to do 20 sutras by heart per day. Requesting all of you to follow that. I am sure many of you are already doing. Fluent readers, please read 20 sutras per day minimum. And same way, the memorizers also, please memorize 20 sutras per day. Fluent readers can lead with more. Dhanyavadaha. Loka samasta sukhino bhavantu. Ram Ram Ram. Sarvebhyaha namaskara.